संस्कृत ईपीजी पाठशालायां भवतां सर्वेषां स्वागतम्। मम नाम रमेशकुमार पाण्डेयः। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य कुलपतिः। अद्य वयम् अस्मिन् पाठे ध्वन्यालोकस्य चतुर्थोद्योतम् अधिकृत्य ध्वनिनिरूपणप्रयोजनानन्तरम् एव विमृशामः। तत्र अस्मिन् पाठे ये मुख्याः विषयाः सन्ति तेषु आदौ प्रस्तावना, ततः परं ध्वनिनिरूपणप्रयोजनानन्तरं गुणीभूतव्यङ्गे अपि वाण्याः नवत्वम्, अविवक्षितवाच्यध्वनेः उदाहरणम्, अर्थान्तरसंक्रमितोदाहरणं, विवक्षितान्यपरवाच्योदाहरणं, युक्त्यनुसरणस्य प्रेरणा, रसपरिग्रहात् काव्यनूतनत्वं, विवक्षितान्यपरवाच्यशब्दशक्त्युद्भवः, अर्थशक्त्युद्भवः, कविप्रौढोक्तिः, कविनिबद्धवक्तृप्रौढोक्तिः। इमे विषयाः मुख्यतः प्रतिपादनीयाः सन्ति। आदौ प्रस्तावना प्रस्तूयते। आनन्दवर्धनेन ध्वन्यालोके काव्यस्यात्मा ध्वनिरिति प्रतिज्ञावाक्यरूपेण प्रतिपाद्य तद्विरोधिमतखण्डनपूर्वकं प्रतीयमानार्थवैशिष्ट्यं ध्वनिस्वरूपं च प्रत्यपादि। द्वितीयोद्योते व्यङ्ग्यमुखेन ध्वनिभेदाः प्रतिपादिताः। अविवक्षितवाच्यः विवक्षितान्यपरवाच्यः असंलक्षकक्रमरूपात्मा रसवदलङ्कारतो ध्वनेः पार्थक्यं रसादिसम्बन्धेनैव काव्ये गुणालङ्कारयोः स्थितिः, विवक्षिताभिधेयध्वनिकाव्यस्य आत्मरूपस्य रसादेः आनन्त्यं, रसालङ्कारयोः सम्बन्धनिरूपणं, ध्वनिकाव्यस्य विविधस्थितीनां निरूपणं, पूर्णध्वनिलक्षणस्वरूपं, सर्वस्यैव प्रभेदेषु स्फुटत्वेनावभासनं यद्व्यङ्ग्यस्याङ्गीभूतस्य सम्पूर्णं ध्वनिलक्षणम्। एवं सोदाहरणं ध्वनिभेदाः प्रतिपादिताः सन्ति। तृतीयोद्योते व्यञ्जकमुखेन ध्वनिप्रभेदाः निरूपिताः सन्ति। अत्र व्यञ्जकता दृष्ट्या वर्ण पद पदावयव वाक्यसङ्घटना प्रबन्धानां व्यञ्जकत्वं निरूपितम्। द्वितीयोद्योते व्यङ्ग्यमुखेन ध्वनिनिरूपणं कृतं, किन्तु अत्र व्यञ्जकमुखेन। अस्मिन् उद्योते सङ्घटनास्वरूपम् असमासा समासेन मध्यमेन च भूषिता तथा दीर्घसमासेति त्रिधा सङ्घटनोदिता इति प्रतिपाद्य तत्र गुणरसाद्यन्वितिः प्रतिपादिता। प्रबन्धेषु रसादिव्यञ्जकता हेतुरूपेण बिम्बाद्यौचित्ययोजना, रसोचितकथांशकल्पना, रसाभिव्यक्तये सन्धिसन्धङ्ग्ययोजना, अनुरूपालङ्कारयोजना च निरूपिताः। रसयोजना विषये अनेकधा प्रतिपादनमत्र तेन कृतं। वृत्तिरीतिविषयेपि विचारः प्रवर्तितः। अत्रान्ततः ध्वनेः उक्तलक्षणीयतावादस्य खण्डनमपि विहितं। चतुर्थोद्योतात् पूर्वम् एते विषयाः ध्वन्यालोककारेण प्रस्तुतीकृताः सन्ति। ध्वनेः निरूपणस्य अन्यानि प्रयोजनानि प्रस्तूयन्ते। ध्वनेर्यः सगुणीभूतव्यङ्ग्याध्वा प्रदर्शितः अनेनानन्त्यमायाति कवीनां प्रतिभागुणः। येष ध्वनेर्गुणीभूतव्यङ्ग्यस्य च मार्गः प्रकाशितः तस्य फलान्तरं कविप्रतिभानन्त्यम्। एवम् उद्योतत्रयोक्तप्रकारैः विप्रतिपत्तीनां ध्वनिविरुद्धविचाराणां निरासार्थं निराकरणहेतवे ध्वनिं सप्रपञ्चं सविस्तरं भेदोपभेदसहितं व्युत्पाद्य विशेषरूपेण निरूप्य तद्व्युत्पादने ध्वनिर्विशेषनिरूपणप्रयोजनानन्तरं प्रथमोद्योते प्रथमकारिकायां सहृदयमनःप्रीतये इति रूपात् प्रतिपादितात् प्रयोजनादन्यत् प्रयोजनम् उच्यते, निरूप्यते। सगुणीभूतव्यङ्ग्यस्य गुणीभूतव्यङ्ग्यसहितस्य ध्वनेः काव्यविशेषस्य यो अध्वा मार्गः प्रस्थानं प्रदर्शितः प्रकटीकृतः अनेन गुणीभूतव्यङ्ग्यसहितध्वनिमार्गेण आनन्त्यम् असीमविस्तरम् आयाति, प्राप्नोति। योऽयं गुणीभूतस्य च मार्गः आलोकितः तस्य
फलानन्तरम् अन्यत् फलं कवि प्रतिभानन्त्यं कथमिति चेत् अतो ह्यन्यतमेनापि प्रकारेण विभूषिता वाणी नवत्वम् आयाति पूर्वार्थान्वयवत्यपि। अतो ध्वनेः उक्तप्रभेदमध्यात् अन्यतमेनापि प्रकारेण विभूषिता सती वाणी पुरातनकविनिबद्धार्थसंस्पर्शवत्यपि नवत्वम् आयाति। कथं केन हेतुना प्रतिभानन्त्यं भवतीति समादधाति। अतो हि अन्यतमेन इत्यादिना अतः उक्तेभ्यः ध्वनिप्रभेदेभ्यः हि निश्चयेन अन्यतमेनापि पूर्वप्रतिपादितप्रभेदेषु एकेनापि प्रकारेण भेदेन विभूषिता सज्जिता वाणी कविवाक् कमपि ध्वनिप्रकारमाधृत्य वर्णयन्ती सती पूर्वो यो अर्थः वर्णितोऽर्थः तेन अन्वयः अभिसम्बन्धः तद्वती सत्यपि पुरातनकविवर्णितम् अर्थं निरूपयन्ती अपि इत्यर्थः। नवत्वं नूतनत्वम् आयाति प्रतिभासयति। तात्पर्यमिदं यत् वाल्मीकिव्यासकालिदासादिभिः पुरातनप्रशस्तकविभिः प्रायः सकलार्थजातस्य स्पृष्टत्वात् किमपि नूतनं नावशिष्यते। तथापि परवर्तिभिः कविभिः वर्ण्यते चेत् नूतनैः कविभिः पिष्टपेषणवत् भावकानां कृते वैमनस्यायैव कल्पते। किन्तु व्यङ्ग्यव्यञ्जकभावनिष्ठे तु काव्ये व्यङ्ग्यानां व्यञ्जकानां च अपरिमितत्वात् वर्णनीयप्रकारतया अपि आनन्त्यं भवति। ध्वनिविधिना वर्णिता तयेवार्थाः निरवधयो भवन्तीति। तथा हि अविवक्षितवाच्यस्य ध्वनेः प्रकारद्वयश्रमाश्रयेण नवत्वं पूर्वार्थानुगमेऽपि यथा स्मितं किञ्चिन्मुग्धं तरलमधुरो दृष्टिविभवः परिस्पन्दो वाचामभिनवविलासोर्मिसरसः गतानाम् आरम्भः किसलयितलीलापरिमलः स्पृशन्त्यास्तारुण्यं किमभिनरम्यं मृगदृशः इत्यस्य स बिभ्रमस्मितोद्भेदा लोलाक्षः प्रस्खलद्गिरः नितम्बालसगामिन्यः कामिन्यः कस्य न प्रियाः इत्येवमादिषु श्लोकेषु सत्स्वपि तिरस्कृतवाच्यध्वनिसमाश्रयेण अपूर्वत्वम् एव प्रतिभासते। पुरातनकविप्रणीतभावम् अनुहृत्य नूतनकविना प्रणीते काव्येऽपि नवत्वं भवति। तथ्यमिदं प्रमाणीकर्तुं ध्वनिकारो अविवक्षितवाच्यस्य ध्वनेः अर्थान्तरसंक्रमित अत्यन्ततिरस्कृतवाच्यभेदौ सोदाहरणं प्रस्तौति। तत्र अत्यन्ततिरस्कृतवाच्यस्योदाहरणम् आरब्धयौवनां कश्चिद्वर्णयति। तारुण्यं यौवनं स्पृशन्त्याः प्रविशन्त्याः मृगदृशौ हरिणेक्षणायाः किमिभिः न रम्यं रमणीयं भवति। अंकुरितयौवनायाः सर्वं रमणीयं भवतीति सर्वत्र योज्यं। तथा हि किञ्चित् ईषत् स्मितं हसितं मुग्धं मनोहरं दृष्टिविभवः विलोकनसम्पत् तरलः चञ्चलः अतीव मधुरः प्रियः वाचां परिस्पन्दः वाणीनां स्फुरणम् अभिनवविलासोर्मिसरसः नूतनविलासोक्तिभिः विभ्रमवचनैः सरसः रसमयः गतानां सञ्चरणानाम् आरम्भः उपक्रमः किसलयितः पल्लवितः विकसितः हेलायाः परिमलः संघर्षणादिनोत्पन्ने जनमनोहरे गन्धे परिमल इत्यमरः विभ्रमराशिर्यत्र तादृशो भवतीति। अत्र स्मितम् इत्यादि श्लोकस्य अपूर्वत्वमेव प्रतिभासते इत्यग्रिमेण सम्बन्धः। तत्र प्राचीनं तदर्थकं पद्यं प्रस्तौति स बिभ्रमित्यादि। स्मितस्य उद्भेदो विकासः स्मितोद्भेदः विभ्रमेण शृङ्गारचेष्टाविशेषेण सहितः स्मितोद्भेदो यासां तास्तथोक्ताः प्रस्खलन्त्यो भेदेन त्रुट्यन्तो गिरो वाचो यासां तास्तथा नितम्बाभ्याम् अलसं गन्तुं शीलं
आसाम् एवं भूता लोलाक्षः चपलनयनाः कामिन्यः कस्य न प्रियाः स्युः अपितु सर्वस्यैव इत्याशयः। एवं ईदृशम् आदर्येषां तादृशेषु अन्येषु श्लोकेषु सत्स्वपि अस्येति पूर्वेणान्वयः स्मितमित्यादेः काव्यस्य तिरस्कृतो बाधितो वाच्यो येषु तादृशाः ये ध्वनयः काव्यविशेषाः तेषां समाश्रयेण तान् समाश्रित्य इत्यर्थः। अपूर्वत्वं नूतनत्वम् एव प्रतिभासते। तात्पर्यमिदं यन्मुग्धविभवादि पदवाच्यार्थाः बाधितत्वात् अत्यन्ततिरस्कृताः सन्तो लक्षणया अर्थान्तरं लक्षयन्तः क्रमेण सौन्दर्यातिरेक सकलहृदयहरण दक्षत्वादि स्पृहणीयतमत्वानि व्यञ्जयन्तो व्यञ्जना महिम्ना अभिनवीक्रियमाणा ध्वनिभूय सुतरां भासन्ते। अर्थान्तर संकृत वाच्यध्वनेः उदाहरणं यः प्रथमः स तु तथा हि हतहस्ति बहलपललाशी स्वापदगणेषु सिंहः केनाधरी क्रियते इत्यस्य स्वतेजः क्रीतमहिमा केनान्येनातिशय्यते महद्भिरपि मातङ्गैः सिंहः किमभिभूयते इत्येवमादिषु श्लोकेषु सत्स्वपि अर्थान्तर संक्रमितवाच्यध्वनिसमाश्रयेण नवत्वं यः प्रथमः मुख्यः स तु प्रथमः मुख्यः एव न तु गौडो भवति। तथा हि हतानां स्वयं घातितानां हस्तिनां बहलानि विपुलानि मांसानि अश्नाति इत्येवं शीलो सिंहः मृगेन्द्रः श्वापदगणेषु हिंस्रपशुसमूहेषु सिंहः पराक्रमातिशायी केन स्वापदेन अधरीक्रियते न केनापि इत्यर्थः। इत्यस्य श्लोकस्य नवत्वम् इत्यग्रिमेण श्लोकेन सम्बन्धः। एतत् समानार्थकं प्राचीनं पद्यं स्वतेजसा स्वप्रभावेण क्रीतो अर्जितो महिमा महत्त्वं येन तादृशो जनः केनान्येन अतिशय्यते अतिक्रम्यते तथा हि महद्भिर्विशालकायैः अपि मातङ्गैः हस्तिभिः सिंहः स्वतेजो अर्जितमहिमा किमभिभूयते पराभूयते नैव पराभूयते इत्याशयः। इत्येवमादिषु ईदृशेषु समानार्थेषु अनेकेषु सत्स्वपि उभयोरपि अर्थान्तरसंक्रमित वाच्यध्वनिरूपता समाश्रयणात् यः प्रथमः इत्यादि काव्यस्य नवत्वमेव। पुरातनैः शब्दार्थैरपि व्यञ्जनाशक्त्या नूतनव्यङ्ग्यार्थप्रतिपादनात् काव्यस्य ध्वनिरूपतां प्राप्तस्य नवत्वमेव इत्यर्थः। विवक्षितान्यपरवाच्यस्य उदाहरणं विवक्षितान्यपरवाच्यपरः यः अपि उक्तप्रकारसमाश्रयेण नवत्वं यथा निद्राकैतविनः प्रियस्य वदने विन्यस्य वक्त्रं वधूः बोधत्रासनिरुद्धचुम्बनरसाप्याभोगलोलं स्थिता वैलक्ष्याद्विमुखी भवेदिति पुनः तस्याप्यनारम्भिणः साकाङ्क्षप्रतिपत्तिनाम हृदयं यातं तु पाटं रतेः इत्यादेः श्लोकस्य शून्यं वासगृहं विलोक्य शयनादुत्थाय किञ्चिच्छनैः निद्राव्याजमुपागतस्य सुचिरं निर्वर्ण्यपत्युर्मुखं विस्रब्धं परिचुम्ब्य जातपुलका मालोक्य गण्डस्थलीं लज्जा नम्रमुखी प्रियेण हसता बालाचिरं चुम्बिता इत्यादिषु श्लोकेषु सत्स्वपि नवत्वम् एवं अविवक्षितवाच्यस्य ध्वनेः प्रकारद्वयस्याश्रयेण काव्यस्य नूतनत्वम् उदाहृत्य विवक्षान्यपरवाच्यस्य ये असंलक्ष्यक्रमादयः प्रकाराः तेषां समाश्रयेण काव्यस्य नवत्वम् उदाह्रियते। निद्रति वधुर्नवोढा निद्रायां कैतवी तस्य कृतकसुप्तस्य प्रियस्य पत्युर्वदने मुखे वक्त्रं स्वमुखं विन्यस्य प्रियमुखसंस्पर्शजन्य दिव्यसुखलाभलोभादासज्य बोधत्रासेन प्रियतमनिद्राभङ्गभयेन निरुद्धो हठात् प्रवर्तमानोऽपि कथञ्चित् क्षणमात्रं धृतचुम्बनरसचुम्बनाभिलाषो यथा तादृश्यपि आभोगेन चुम्बनरसविस्तरेण
विलोलं यथा स्यात् तथा स्थिताभूत् वैलक्ष्यान्यत् प्रबोधजन्य लज्जायाः कारणात् कदाचित् इयं विमुखी भवेदिति हेतोः अनारम्भिणः चुम्बनादि अनारम्भमाणस्य तस्यापि प्रियस्यापि आकाङ्क्षा सहिता साभिलाषा प्रतिपत्तिः स्थितिः प्रवृत्तिर्वा यस्य तादृशं रुहिरुहिका कदर्थितं न तु मनोरथ संपत्ति चरितार्थम इति लोचनकारो अभिनव गुप्तः। उत्कंठा कदर्थितं यद्यपि हृदयं तु तथापि रतेः परस्पर जीवित सर्वस्वाभिमान रूपायाः परिनिवृत्तेः पारं परिणतत्वं यातं परिपूर्णीभूत एव श्रृंगारः इत्याशयः इति श्लोकस्य नवत्वम् इत्यग्रिमेणान्वयः। तत्तुल्यार्थकं प्राचीनं पद्यम् उदाहरति। शून्यमित्यादि वासं गृहं शयनगृहं शून्यं निर्जनं तेनोद्दीपनातिशयो द्योतते। विलोक्य दृष्ट्वा शयनात् तल्पात् किंचित् अपरकायमात्रेण न तु सर्वतः शनैः मंदं वलयादिकार्येण विनैव अन्यथा पतिनिद्राभङ्गः स्यादित्यर्थः। उत्थाय निद्रया व्याजं मिषम् उपागतस्य शयित इति अभिनययुत इत्याशयः। पत्युर्मुखं सुचिरं निद्रा निर्णयाय प्रणयादतिरेकाद्वा निर्वर्ण्य विलोक्य विश्रब्धं निश्चिन्तं सुषुप्ति विश्वासं यथा स्यात् तथा परिचुम्ब्य परितः कपोलनेत्रप्रान्तयोश्चुम्बनं विधाय गण्डस्थलीं कपोलप्रदेशं जातपुलकां रोमाञ्चितम् आलोक्य लज्जया पति जागर्ति निर्णयेन स्वरहस्य प्रकाशनेन ह्रिया नम्रमुख्या हसता स्वाविलषितस्य यत्नं विनैव सिद्धेः इत्याशयः। प्रियेण बाला मुग्धा चिरं लज्जापगमः संभोग स्वीकारश्च यावत् भवेत् तावत् पर्यन्तं चुम्बिता अभूत् इत्यर्थः। इत्यादि श्लोक समानार्थेषु अन्येषु श्लोकेषु सत्स्वपि निद्रा कैतविनः इत्यादेः असंलक्षक्रमध्वनि समाश्रयेण नवत्वमेव। द्वयोः पद्ययोः यद्यपि संभोग श्रृंगार एव व्यज्यते तथापि अनुभवभेदात् स्वरूप निष्पादने भेद एव। मूलग्रन्थे यथा वा तरंगभ्रूभंगा इत्यादि श्लोकस्य नानाभंगी भ्रमद्भ्रूः इत्यादि श्लोकापेक्षया अन्यत्वं। तरंगभ्रूभंगेति पद्यं द्वितीयोद्योते रसवदलंकार प्रसंगे समुदाहृतम्। एवं ध्वन्यालोककारः प्रतिपादयति यत् युक्त्यानयानुसर्तव्यो रसादिबहुविस्तरः मिथोप्यनन्ततां प्राप्तः काव्यमार्गो यथाश्रयात्। बहुविस्तरोऽयं रसभावतदाभासादि लक्षणो मार्गः स सर्वम् एव अनया पूर्वप्रतिपादितया युक्त्या अनुसर्तव्यः। यस्य रसादेः आश्रयात् अयं काव्यमार्गः पुरातनैः कविभिः बहुप्रकारको मिथः परस्परम् अपि अनन्ततां प्राप्तः। रसभावभासादीनां हि प्रत्येकं विभावानुभाव व्यभिचारी समाश्रयात् अपरिमितत्वं यथोक्तं प्राक्। तस्यांगानां प्रभेदाजे प्रभेदा स्वगताश्च ये तेषाम् आनन्त्यमन्योन्य संबंध परिकल्पने यथोक्तम्। अपारे काव्य संसारे कविरेकः प्रजापतिः यथास्मै रोचते विश्वं तथेदं परिवर्तते। गाथा चात्रकृतयो महाकविना अतः ठिये वीतः सठ्ठियेब्ब हिययम्मि आनिवेशेयि अथ विससे सा जयई विकौकै गोवरावाणी। अतथा स्थितानपि तथा स्थितानिव हृदये या निवेशयति अर्थविशेषान् सा जयति विकटकविगोचरा वाणी। तदित्थं रसभावाद्याश्रयेण काव्यार्थानाम् आनन्त्यं सुप्रतिपादितं। महाकविना गाथा सप्तशतीकारेण अपरेण केनचिद्वा प्रोक्तम्। अतथा स्थितानपि जगति न तथा भूतानपि अर्थविशेषान् हृदये निवेशयति। सहृदय हृदयं तथा भूतानेव तान् जगन्मयान् पदार्थान् स्वीकर्तुं विवशीकरोति। विकटकविगोचरा वाणी महान् कविगोचरः
कवि प्रजापति वर्णनीयो अर्थो यस्याः सा वाणी काव्यवाक् महाकविवाणी प्रसादेन तद्वर्णनीयो अर्थो विपुलो निःसीमा संपद्यते। अतएव सा वाणी जयति सर्वोत्कर्षेण विद्यते। इत्थं प्रकारेण रसभावाद्याश्रयेण रसभावादीन् आश्रित्य वर्णितानां काव्यार्थानाम् अनन्तप्रकारत्वं सर्वथा परस्पर नवीनत्वम् इत्याशयः। एतदेव उपपादयितुम् उच्यते। दृष्टपूर्वा अपि ह्यर्थाः काव्ये रसपरिग्रहात् सर्वे नवा इवा भान्ति मधुमास इव द्रुमाः। एतदेवोपपादयितुम् इदमेव उपपत्त्या युक्त्या निरूपयितुम् उच्यते। कथ्यते पूर्वं दृष्टाः प्रत्यक्षादिप्रमाणैः प्राचीनकविवर्णनेन अवलोकिता अपि अर्थाः पदार्थाः काव्यरसस्य परिग्रहो योजनं व्यञ्जनमिति यावत् तस्मात् अत्र रसपदं त्रिविधस्यापि व्यङ्ग्यस्य उपलक्षणं। सर्वे सकलाः अपि ते मधुमासे वसन्तमासे द्रुमा इव आभान्ति आसमन्तात् दृश्यन्ते। कारिकेयं तृतीयकारिकायाः मतं पुष्णाति। तथा हि विवक्षितान्यपरवाच्यस्यैव शब्दशक्त्युद्भव अनुकरणरूपव्यङ्ग्यप्रकारसमाश्रयेण नवत्वं। यथा धरणीधारणाय अधुना त्वं शेषः इत्यादेः। शेषो हिमगिरिस्त्वं च महान्तो गुरुवः स्थिराः यदलङ्घितमर्यादाश्चलन्ति बिभ्रते भुवम् इत्यादिषु सत्स्वपि ध्वनिप्रकारान्तरसमाश्रयेण दृष्टपूर्वस्यापि अर्थस्य नूतनत्वं स्फुटीकरोति। विवक्षितान्यपरवाच्यस्य असंलक्षक्रमप्रकारसमाश्रयेण प्राचीनार्थस्य यन्नवीनत्वम् उदाहृतं तस्यैव यः संलक्षक्रमप्रकारान्तर्गतशब्दशक्त्युद्भव अनुकरणरूपव्यङ्ग्यप्रकारः तत्समाश्रयेण दृष्टपूर्वाणामपि अर्थानां नवत्वम् उदाह्रियते इत्याशयः। कश्चित् राजानं स्तौति। हे राजन्, शेषः सहस्रफणो नागः, हिमगिरिः हिमालयः, त्वं च महान्तो महत्वशालिनः गुरवः श्रेष्ठाः स्थिराः दृढाः यतो न लङ्घिता तिरस्कृता मर्यादा लोकस्थितिः यैः तथा भूता यूयं चलन्तीं कम्पमानाम् अस्थिरां भुवं पृथिवीं बिभ्रथ धारयथ पालयथ इत्येवं विधेषु सस्वपि नूतनत्वं। तस्यैव अर्थशक्त्युद्भवानुकरणरूप व्यङ्ग्यसमाश्रयेण नवत्वं। यथा कृतेवरकथालापे कुमार्यः पुलकोद्गमैः सूचयन्ति स्पृहामन्तर्लज्जयावनताननाः इत्यादिषु सत्सु तस्यैव विवक्षितान्यपरवाच्यस्यैव अर्थशक्त्युद्भव अनुकरणरूपव्यङ्ग्यस्य प्रकारसमाश्रयेण दृष्टपूर्वार्थानां नवत्वम् उदाहरति। एवं वादिनि देवर्षौ पार्श्वे पितुरधोमुखी लीलाकमलपत्राणि गणयामास पार्वती। कालिदासस्य कुमारसम्भव महाकाव्यस्य षष्ठसर्गस्य श्लोकोऽयं। देवर्षौ अथर्वाङ्गिरसि एवं वादिनि सति पितुः हिमालयस्य पार्श्वे पार्वती अधोमुखी सति स्वविवाहवृत्तान्तश्रवणलज्जया नम्रवदना स्वपाणिस्थस्य लीलाकमलस्य पत्राणि गणयामास। अस्य श्लोकस्य वक्ष्यमाणप्रकारेषु श्लोकेषु सत्स्वपि नवत्वम् इति सम्बन्धः। तत्सम्बद्धं प्राचीनं श्लोकम् उदाहरति। वरकथालापे वरवृत्तान्तप्रस्तावे कृते सति गुरुजनैः इति शेषः लज्जया स्वविवाहचर्चाश्रवणजन्यह्रिया याः कुमार्यः कन्यकाः अवनतमनाः सत्यः पुलकोद्गमैः हर्षजन्यरोमाञ्चोदयैः अन्तर्मनसि स्थितानां स्पृहां विवाहेच्छां सूचयन्ति प्रकाशयन्ति इति। अर्थशक्त्युद्भवानुरणनरूपव्यङ्ग्यस्य कविप्रौढोक्तिनिर्मितशरीरत्वेन नवत्वं। यथा सज्जै सुरहि मासो इत्यादेः। सुरभिसमये प्रवृत्ते सहसा प्रादुर्भवन्ति रमणीयाः रागवतामुत्कलिकाः सहैव सहकारकलिकाभिः इत्यादिषु सत्सु
अपि अपूर्वत्वमेव। एवं वादिनीत्यादिना पूर्वं स्वतः संभविनं व्यञ्जकमाश्रित्य स्थितम् अर्थशक्त्युद्भवसंलक्ष्यक्रम व्यङ्ग्यध्वनिप्रकारमवलम्ब्य निर्मितस्य काव्यस्य नूतनत्वम् उदाहृतम्। सम्प्रति तस्यैव कविप्रौढोक्तिनिर्मितं शरीरं वाच्यार्थरूपं व्यञ्जकत्वे नेष्टं तस्य तादृशस्य ध्वनेः नवत्वम् उदाहरति। सज्जेहि सुरहि मासो णदाव उपोयुजुव इण लक्त्वसुहे अहिणवसः आरमुहे णवपल्लवपत्तले अणङ्गस्य सरे। सज्जयति सुरभिमासो न तावदर्पयति युवतिजनलक्ष्यमुखान् अभिनवसहस्रकारमुखान् नवपल्लवपत्रलान् अनङ्गस्य शरान्। इयं गाथा द्वितीयोद्योते कविप्रौढोक्तिमात्रनिष्पन्नशरीरोदाहरणरूपेण समुद्धृता। अत्र अचेतनो वसन्तः शरनिर्माता, अनङ्गो धानुष्कः, आम्रमञ्जर्यः शराः इत्यादिरूपोऽर्थः केवलं कविप्रौढोक्त्या सिद्धशरीरः अर्थः मन्मथोन्माथस्यारम्भं क्रमेण गाढीभविष्यन्तं व्यनक्तीति संलक्ष्यक्रमात् शक्त्युद्भव कविप्रौढोक्ति सिद्धवस्तु व्यङ्ग्यध्वनिः। अत्र कविप्रौढोक्त्या प्रतिपादितत्वात् एवार्थस्य व्यञ्जकता। अस्याः गाथायाः समानार्थकं प्राक्तनं पद्यं सुरभिसमये इति विद्यते। सुरभिसमये वसन्तऋतौ प्रवर्तमाने सति सहकारेषु कलिकाभिः रसालयेषु मञ्जरीभिः सहैव रागवतां प्रणयिजनानाम् उत्कलिकाः उत्कण्ठा रमणीयाः मनोरमाः प्रादुर्भवन्ति उत्पद्यन्ते। सुतराम् उद्दीपको वसन्तः इत्यर्थः। इत्यादिषु समानार्थकेषु पूर्वमेव विद्यमानेष्वेव सज्जेहित्यादि गाथायाः ध्वनिप्रकारता समाश्रयेण अपूर्वत्वं नूतनत्वमेव। मूलग्रन्थे अर्थशक्त्युद्भवानुकरणरूपव्यङ्ग्यस्य कविनिबद्ध वक्तृप्रौढोक्तिमात्रनिष्पन्नशरीरत्वेन नवत्वं। यथा बाणीय हत्तिदन्ता कुतो अम्हाण बाघ्यकित्तीय जावलुलियाल अमुही घरम्मि परिसक्कये सुहृणा। वाणिजक हस्तिदन्ताः कुतोऽस्माकं व्याघ्रकृत्ययश्च यावल्लुलितालकमुखी गृहे परिषक्वते सुनुषा। इति गाथार्थस्य करिणी वेहब्ब अरो महपुत्तो एक्ककाण्डविडिवायि अहसोन्हाये तह कहो जह कंडकरंडकं वहई। करिणी वैदभ्यकरो मम पुत्र एककाण्डविनिपाति हतस्नुषया तथा कृतो यथा काण्डकरण्डकं वहति। एवमादिस्वर्थेषु सत्स्वपि अनालीढतयैव यथा व्यङ्ग्यभेदसमाश्रयेणापि ध्वनेः काव्यार्थानां नवत्वं। ध्वनेः प्रकारान्तरसमाश्रयेण काव्यार्थस्य नवत्वम् उदाहरणे बाणीय इति गाथा समुद्धृता। इयं गाथा तृतीयोद्योते समुद्धृता। तस्या एव संक्षिप्तसङ्केतौ अत्र कृतः। अर्थशक्त्युद्भव संलक्ष्यक्रमव्यङ्ग्यध्वनेः कविनिबद्धवक्तृप्रौढोक्तिसिद्धशरीरे नवीनत्वस्य प्रतिपादनाय गाथेयं समुदाहृता। अस्याः गाथायाः समानार्थिका प्राचीना गाथा करिणीवेः इति विद्यते। अस्याः अर्थः एकेन काण्डेन वाणेनैव विनिपातयतीत्येवं शीलः करिण्याः हस्तिन्याः वैधव्यकरः सौभाग्यनाशकः गजहन्ता इत्यर्थः। मम पुत्रः साम्प्रतं हतया जीविकाप्रतिबन्धकारित्वात् दुष्टया स्नुषया पुत्रबद्ध्वा तथा सततसुखविलासरतः कृतः। यथा काण्डान्तं बाणानां करण्डकं पात्रं तूणीरम् इति यावत् न तु गजनिपातनक्षमो भवति। तेन कुतो मद्गृहे गजदन्तानां कृत्तीनां च सम्भवः इति व्याधपिता वणिजं प्रति ब्रूते। यथा व्यङ्ग्यस्य भेदाः विविधरसाद्यलङ्कारवस्तुरूपाः तेषां समाश्रयेण तान् प्रकाशयताम् इत्यर्थः। ध्वनेः ध्वनिप्रकारम् आश्रितस्य काव्यस्य काव्यार्थानां काव्यवर्णितवाच्यार्थानां नवत्वम् आनन्त्यम् उत्पद्यते। तथैव व्यञ्जकस्य ये भेदाः प्रबन्ध वाक्य पद पदांश वर्ण लिंग वचन
संघटनादिरूपाः तेषां समाश्रयेणापि तद्रूपेण व्यञ्जकत्वेन निबद्धानामपि तेषां काव्यार्थानां नवत्वम् उत्पद्यते। अत्र व्यङ्ग्यभेदाः दिङ्मात्रमुदाहृता अपि व्यञ्जकभेदास्तु ग्रन्थविस्तारभयात् न उदाह्रियन्ते। इदानीं विषयसङ्ग्रहः प्रस्तूयते। एवं प्रकारेण आनन्दवर्धनाचार्यः काव्यस्यात्मा ध्वनिः इति प्रतिज्ञावाक्यं समुद्घोष्य तस्य ध्वनेः विविधाः प्रकाराः प्रदर्शिताः। कुत्रचित् व्यञ्जकमुखेन ध्वनेः प्रकाराः, क्वचिच्च व्यङ्ग्यार्थमुखेन ध्वनेः प्रकाराः प्रदर्शिताः। पुनः कथं तावत् अर्थे नवत्वम् आयाति, अर्थानन्त्यं भवति, एतदपि सोदाहरणं तेन प्रतिपादितम्। यथा व्यङ्ग्यस्य भेदाः विविधरसाद्यालङ्कारवस्तुरूपाः तेषां समाश्रयेण तान् प्रकाशयताम् इत्यर्थः ध्वनेः ध्वनिप्रकारम् आश्रित्य काव्यस्य काव्यर्थानां काव्यवर्णितवाच्यार्थानां नवत्वम् आनन्त्यम् उत्पद्यते। तथैव व्यञ्जकस्य ये भेदाः प्रबन्ध वाक्य पद पदांश वर्ण लिंग वचन संघटनादिरूपाः तेषां समाश्रयेणापि तद्रूपेण व्यञ्जकत्वेन निबद्धानामपि तेषां काव्यार्थानां नवत्वम् उपपद्यते। एवं व्यङ्ग्यभेदाः दिङ्मात्रं तेन अत्र उदाहृताः। व्यञ्जकभेदास्तु तथैव यथावसरे तेन उपपादिताः। एवं प्रकारेण व्यङ्ग्यभेदाः अथ च व्यञ्जकभेदाः तेन यथायथं प्रतिपादिताः। एवं तेन अस्मिन् पाठे काव्यार्थानां नवत्वं प्रतिपाद्य तेन एतत् प्रमाणीकृतं यत् यदि प्रतिभा वर्तते, यदि तत्र ध्वनेः चमत्कारः वर्तते, तर्हि नवत्वम् आयाति। एवं प्रकारेण तेन व्यङ्ग्यभेदाः प्रतिपादिताः, व्यञ्जकभेदाश्च प्रतिपादिताः। धन्यवादाः।